ध्यानम् खड्गं चक्रगतेषु चापपरिकान् शूलं पुशुण्डिं शिरः शङ्खं सन्तततिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्म्यद्युतिमास्य पाददशहां सेवे महाकालिकां यामस्तो स्वतिते हरो कमलजो हन्तुं मधुकैटभम् अक्षरस्परसुं तदेषु कुलिसं पद्मं तनुकुण्डिकां दण्डं शक्तिमसिञ्ज सर्मजलजं गण्डां सुराभाजनं शूलं पाशसुदर्शनेश तदधीं हस्तैः प्रभालप्रभा सेवे सौरिभवर्धिनीमिह महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानिशङ्गमुशले शक्रं तनूशायकं हस्ताब्जे ददतीं गणान्तविलस सीतां सुदुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगदाम् आधारभूता महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी माधर्मे मधुकैडभग्नि महिषप्राणाबहाराध्य मे हेला निर्मितधूम्रलोचनवते हे चण्डमुण्डार्दिनी निःशेषकृतरक्तबीजतनुजे नित्ये निसुम्बाबहे शुम्भध्वंसिनी सिंहरागदुरितं दुर्गे नमस्तेऽम्बिके। अथ प्रथमोऽध्यायः। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्डेयोवाच सावर्णिर्सूर्यतनयो यो मनुद्गद्यदेष्टमः निशामय तदुत्पत्तिं विस्तरात् गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभाग सावर्णिस्तनयोरवेः स्वारोषिषेन्तरे पूर्वं चैत्रवंशः समुद्भवः सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभूषद्रवो भूप कोला विद्वंसिनस्तथा तस्य धैर्यभवद्युद्धम् अधिप्रबलदण्डिनः न्यूनैरभिर्सधैर्युद्धे कोला विद्विंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिभोऽभवत् आक्रान्तः स महाभाग तैस्तदा प्रबलारिभिः अमाद्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलं चाबहृदं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृदस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राशीत् द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चिञ्च कालं च मुनिना तेन सत्कृतः इदच्चेदश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मत्प्रत्यस्तैः असत्वृत्तैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ती सदा मदः मम वैरी वशं याद कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेज्य कुर्वद्यन्यमहीवृथाम् असंयव्ययशीलस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति एतश्चान्यश्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श च
सपृष्टस्तेन कस्त्वम्भो हेतुश्चागमनेत्रकः ससोग इव कस्मात्त्वं दुर्मणा इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रश्रयावनतो नृपं वैश्यौवाच समाधीर्नाम वैश्योऽहम् उत्पन्नो दनिनां कुले पुत्रधारै निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्धारै पुत्रैराधाय मे धनं वनमव्यागतो दुःखी निरस्तच्चाप्तबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलात्मिकां प्रवृद्धिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं कथं ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रैः धारादिभिर्धनैः केषु किं भवदस्नेहम् अनुबध्नाति मानसं वैश्यौवाच एवमेतत्यदा ब्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यै सद्यज्ञपितृस्नेहं धनलुप्तैर्निराकृतः पदी स्वजनहार्दञ्च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामदे यत्प्रेमभ्रवणं चित्तं विगुणेष्वभिबन्धुषु तेषां कृतेमि निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनः तेष्वप्रीतिषु निष्ठुरं मार्कण्डेयोवाच ततस्तौ सगितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तूतौ यदा न्यायं यथार्हं तेन संविदम् उपविष्टौ कदा काश्चित् चक्रदुर्वैश्यपार्थिवौ राजोवाच भगवन् त्वाम् अहं प्रष्टुम् इच्छाम् एकं वतस्व तत् दुःखाय यन्मे मनसः स्वचित्ता यत्तदां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यदाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृदै पुत्रैर्धारे प्रत्यैस्ततो जितः स्वजनेन च सन्ध्यक्तेषु हार्दि तथाप्यति एवमेव तदाहं च त्वावप्यद्यन्न दुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवेद्येषा विवेकान्धस्य मूढता ऋषिरोवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग व्याधि चैवं पृथक् पृथक् दिवान्तः प्राणिनः केचित् रात्रावन्दास्तथापरे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुभक्षी मृगादयः ज्ञानां च तन्मनुष्याणां यत्तेषां मृगभक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् ततो भयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् सावचञ्चुषु गणमोक्षादृतान् मोहात् पीड्यमानान् भिक्षुदा मानुषा मनुषव्याघ्र साभिलाषा सुधान् प्रति लोभात् प्रत्युपकाराय नन्वेदान् किन्न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरे चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलधाकृष्य मोहाय महामाया प्रयच्छति
तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्या च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि दत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिर्तया सर्वमिदं ततम् तथापि तत्समुत्पत्ति बहुधा श्रूयता मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सान्निध्याभ्यभिधीयते योगनिद्रां यदा विष्णुर्जगद्येकार्णवीकृते आस्तीर्य शेषमभजत् कल्पान्ते भगवान् प्रभुः तदा भावसुरौ घोरौ विज्ञातौ मधुकैढभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माण्डमुद्यतौ सनापि कमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषतः त्वमेव सन्त्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रि च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्रीस् त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिः त्वं शान्तिर्क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाण कुशुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्वति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसत्त्वा किलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पादाति यो जगत् सोऽपि निद्रावशं नीत कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशानमेव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतौ दुरादर्शौ असुरौ मधुकैढभौ प्रबोधं च जगस्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेधौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैढभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथ तदा मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः स
तदृशे चतौ मधुकैडभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्तेक्षणा भक्तं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः धावप्यदिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावृत्तिमर्दं मम ऋषिरुवाच वञ्चिताभ्यामिति तथा सर्वमापोमयं जगत् विलोक्यताभ्यां गतितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तदेत्युक्त्वा भगवता चङ्गचक्रकदाप्रदा कृत्वा चक्रेण वैचिन्ये जगने सरसि दयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते ऐं ॐ स्वस्ति श्री मार्कण्डेयपुराणे शावर्णिके मन्वन्त्रे देवी माहात्म्ये प्रथमः श्रीजगदम्बार्पणमस्तु।